दुर्गासूक्तम् ॐ यातवेदसे सुनवामसोममराति यतो निदहातिवेदः स नः परिषदति दुर्गाणि विश्वानादेव सिन्धम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टा दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्यन्धम् न नावातु विदादिपरिषे अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकम् वाद्यविदातनूना वृतनाजितकुम् सहवानमुग्रमग्निकम् भवेम परमासहस्तात् स नः परिषदति दुर्गाणि विश्वाक्षावद्देवो अतिदुरितात्यग्निः रत्नोषिकमेढ्यो अध्वरेषु धनाश्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमहितो निष्क्रन्दवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवे लोकैः वादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्।